శ్రీ బాలా త్రిపురసుందరి రక్షాస్తోత్రం. సర్వలోకైకజనని సర్వాభీష్టఫలప్రదే రక్ష మాం క్షుద్రజాలేభ్యః పాతకేభ్యశ్చ సర్వదా. జగద్వితే జగన్నేత్రే జగన్మాతర్జగన్మయే జగద్దురితజాలేభ్యో రక్ష మామహితం హర. వాగ్మనః కాయకరణైర్జన్మాन्तरशतार्जिनं तं पापं नाशय देवीशि पाहि मां कृपयानिशं. जन्मान्तरसहस्रेषु यत्कृतं दुष्कृतं मया तन्निवारय मां पाहि शरण्ये भक्तवत्सले. मया कृतान्यशेषानि मदीयैश्च कृतानि च पापानि नाशय स्वाद्य पाहि मां परदेवते. ज्ञानाज्ञानकृतैः पापैः सम्प्राप्तं दुरितं क्षणात् निवारय जगन्मातार्. रकिलैरनिवारितम् असत्कार्यनिवृत्तिं च सत्यकार्यस्य प्रवर्तनं देवतात्मानुसन्धानं देहि मे परमेश्वरी. सर्वाभरणविद्यानां सन्धानेनानुचिन्तनं देशिकाङ्घ्रिस्मृतिं चैव देहि मे जगदीश्वरी. अनुस्यूतपरब्रह्मानन्दामृतनिषेवनम् अत्यन्तनिश्चलं चित्तं देहि मे परमेश्वरी. सदाशिवाद्यैर्दात्यन्तैः देवताभिर्मुनीश्वरैः उपासितं पदं यत्तदेहि मे परमेश्वरी. इन्द्रादिभिरशेषैश्च देवैरसुरराक्षसैः कृतं विघ्नं निवार्याशु कृपया रक्ष रक्ष माम्. आत्मानमात्मानः स्निग्धमाश्रितं परिचारकं द्रव्यदं बन्धुवर्गं च देवेशि परिरक्षणः. उपासकस्य यो मे यथाशक्त्यनुकूलकृत् सुह्यदं रक्षतं नित्यं द्विषन्तमनुकूलय. दैहिकान्ना नाहेतुकात् केवलात् भयात् पाहि मां प्रणतापत्तिभञ्जने विश्वलोचने. नित्यानन्दमयं सौख्यं निर्मलं निरुपाधिकं देहि मे निश्चलं भक्तिं निखिलाभीष्टसिद्धिदे. यन्मया सकलोपायैः करणीयमिति परं तत्सर्वं बोधयस्वाम्ब सर्वलोकहिते रते. प्रदेहि बुद्धिर्योगं तं येन त्वामुपयाम्यहं कामानां ह्यद्य संरोहं देहि मे कृपयेश्वरी. भवाब्दो पतितं भीतमनाथं दीनमानसम् उद्धृत्य कृपया देवी निदेहि चरणाम्बुजे. इति श्री बाला रक्षास्तोत्रम्.